ओम श्री कृष्ण परमात्मने नमः। ओम श्री रामकृष्णाय नमः। श्री कृष्ण परमात्मने नमः। अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ताये भक्तास्त्वां पर्युपासते ये चापेक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेता ते मे युक्ततमा मताः। यो न रुच्यति न एकक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्तं च कूटस्थमचलं ध्रुवम् संयम इन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तं सक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहरव्यरवाप्यते ते तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते श्रद्धया परयोपेता तेषामहं समुद्धता दुःखु संसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसां मय्येव मन आदस्व मयि बुद्धिं निवेशयः निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः अत चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेन समर्थोऽसि मत्कर्मो परमो भव मदर्पमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि हदैतदप्यशक्तोऽसि ततु कुरु यथा भवान् कर्तुं मद्योगमाश्रितः सर्वकर्मात् त्यागाचान्तिरनन्तरम् तथा कुरु यथात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाद् विशिष्यते ध्यानात् कर्मफलत्यागः त्यागाचान्तिरनन्तरम् अद्वेष्टां सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टं सततं योगी यतात्मारूढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मन्योदिजते लोको लोकन्मोदिजते क्षयः हर्षामर्षभयद्योगैः यस्य मुक्तो यस्य च मे प्रियः अनपेक्षस्तुतिर्दक्ष उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यस्मन्योदिजते यो न रुष्यति न द्वेष्टि न शोचति न काञ्चति शुभाशुभपरित्यागी भक्तिमान् मे प्रियो नरः भक्तिमान् यस्य मे प्रियः यो न समशत्रु च मित्रे च तथा मानावमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमत्
वेति येषु धर्मावृतमिदं यथोक्तं पर्युपासते श्रद्धादानमत्परमा भक्तास्ते शिव मे प्रियः हरि ओम्।